उपराष्ट्रपति एम वेंकैया नायडू हैदराबाद स्थितं कोवैक्सीन् सूच्यौषध निर्माण समवायं भारत बायोटेक इत्याख्यं निरैक्षत। बालकानां कृते यथाशीघ्रं कोविड सूच्यौषध विकासाय अमुना वैज्ञानिकाः अभ्यर्थिताः। कोरोनां विरुध्य सूच्यौषधाभियानस्य आन्दोलनमपि राष्ट्रव्यापीकरणाय बलं प्रदत्तं नायडुना। प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः 11:15 वीडियो कॉन्फ्रेंसिंग माध्यमेन सरदार वल्लभभाई पटेल राष्ट्रीय आरक्षि अकादम्यां नवनियुक्तान् IPS अधिकारिणः संबोधयिष्यति। अस्मिन् अवसरे केन्द्रीय गृहमन्त्री अमित शाहः, गृहराज्यमन्त्री नित्यानंद रायश्चापि उपस्थास्यतः। कोविड संक्रमणं विरुध्य देशः युध्यतितराम्। राष्ट्रीय कोरोना सूच्यौषधाभियानस्य अन्तर्गतम् अधुना यावत् 6,45,45 कोट्यधिकानि सूच्यौषधानि सन्ति वितरितानि। केरले विवर्धमान कोरोना प्रकरणानाम् अभिज्ञानाय केन्द्रीय निरीक्षण दलं यात्रारतम्। प्रवर्तन निदेशालयेन महाराष्ट्रस्य पूर्वगृहमन्त्रिणे अनिल देशमुखाय तत्पुत्राय ऋषिकेश देशमुखाय च नूतन समनपत्रं प्रख्यापितम्। उभावपि शतकोटिरूप्यकाणां वञ्चना प्रकरणे सोमवासरे परिपृच्छार्थं समाहूतौ। चीनदेशे भारतस्य राजदूतः विक्रम मिस्री चीनदेशे अध्ययनरत भारतीय छात्रेभ्यः प्रवर्तित यात्राप्रतिबन्धनेषु चिन्तां प्राकटयत्। अपि च टोक्यो ओलिम्पिक क्रीडानुष्ठाने अद्य भारतस्य क्रीडातारका PV सिन्धु महिला एकल स्पर्धायाः उपान्त्यचक्रे विश्वस्य श्रेष्ठक्रीडिकया ताई जू यिंग इत्यनया साकं स्पर्धिष्यति। अभिवादये, अहमस्मि दीप्तिः शर्मा। अत्र भवतीनां च स्वागतं DD न्यूज़ वार्ता प्रसारणे। अस्मिन् अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य शनिवासरे प्रातः 11:15 सरदार वल्लभभाई पटेल राष्ट्रीय आरक्षि अकादम्यां नूतनान् IPS अधिकारिणः वीडियो कॉन्फ्रेंसिंग इति दृश्यश्रव्य माध्यमेन संबोधयिष्यति। अस्मिन् अवसरे केन्द्रीय गृहमन्त्री अमित शाहः, गृहराज्यमन्त्री नित्यानंद रायश्चापि उपस्थास्यतः। सरदार वल्लभभाई पटेल राष्ट्रीय आरक्षि अकादमी भारतीय आरक्षि कार्मिकाणां प्रशिक्षयित्री एका संस्था अस्ति। सरदार वल्लभभाई पटेल राष्ट्रीय पुलिस अकादम्याः उद्देश्यं भारतीय आरक्षि बलेभ्यः अधिकारिणां विनिर्माणम् अस्ति, ये खलु अधिकारिणः सुरक्षादृशा निजदेशेभ्यः देशस्य जनेभ्यः सम्मान साहस समर्पण सेवानां सुदृढ़ भावनाभिः साकं कार्यं कुर्वन्ति, रक्षायाः नेतृत्वं च कुर्वन्ति। उपराष्ट्रपति एम वेंकैया नायडू हैदराबाद स्थितं कोवैक्सीन् सूच्यौषध निर्माण समवायं भारत बायोटेक इत्याख्यं निरैक्षत। बालकानां कृते यथाशीघ्रं कोविड सूच्यौषध विकासाय अमुना वैज्ञानिकाः अभ्यर्थिताः। कोरोनां विरुध्य सूच्यौषधाभियानस्य आन्दोलनमपि राष्ट्रव्यापीकरणाय बलं प्रदत्तं नायडुना। राष्ट्रं कोविड-19 इति वैश्विक संक्रमणम् उन्मूलयितुम् ऐक्यभावेन कार्यरतमस्ति। एतदन्तर्गतं राष्ट्रं कोविड-19 प्रतिरोधी सूच्यौषधाभियाने ह्यः 46 कोटि कोरोना प्रतिरोधी सूच्यौषधस्य महल्लक्ष्यम् अधिप्राप्तवत्। मन्त्रालयः स्पष्ट्यकरोत् यत् ह्यः 44 लक्षतोपि अधिकजनेभ्यः सूच्यौषधानि प्रदत्तानि। अवधेयास्पदं वर्तते यत् शुक्रवासरे 21 लक्षजनाः प्रथमं वारं, 1,40,000 3,00,000 च द्वितीयं वारं कोविड-19 प्रतिरोधी सूच्यौषधं स्वीकृतवन्तः। देशे कोरोना संक्रमण प्रकरणेषु नित्यं नैयून्यं जायमानमस्ति। स्वास्थ्य परिवार मन्त्रालयानुसारं विगत 24 होरासु 44,000तोपि अधिकाः जनाः संक्रमिताः। तत्रैव 6,300,240 जनाः स्वस्थीभूताः। सम्प्रति देशे स्वास्थ्य प्रतिशतता संवर्ध्य 97% संजाता।
राष्ट्रीय रोग नियंत्रण केन्द्रस्य अध्यक्षस्य सुजीत कुमार सिंहस्य नेतृत्वे केन्द्रीय दलं केरल राज्ये कोरोना स्थितेः आकलनाय तिरुवनन्तपुरमं सम्प्राप्तम्। राज्ये निरन्तरं कोरोना 19 प्रकरणेषु जायमानां वृद्धिं दृष्ट्वा केन्द्रीय दलम् अस्य प्रबन्धने राज्यस्य साहाय्यं करिष्यति। There are many concerns. The rising positivity rate is one. Number of cases which are declining everywhere, and Kerala is continuing the transmission. That is another. Let us discuss with the state. It's a comprehensive type of situation. Let us see how the things unfold, and we will visit as per our assessment. We'll discuss with the state district authorities, and whatever will be the final outcome. According to that, we will plan our visit. केन्द्रीय ऊर्जा मंत्री आर.के. सिंह समेषां राज्यानां केन्द्रशासित प्रदेशानां च अतिरिक्त मुख्य सचिवैः, प्रधान सचिवैः, अन्य प्रमुखाधिकारिभिश्च साकं समायोजितम् एकम् अन्तर्जालीय समीक्षोपवेशनम् अध्यक्षितवान्। अस्मिन् अवसरे ऊर्जा राज्यमन्त्री कृष्णपाल गुर्जरः, सचिवः आलोक कुमारः, मन्त्रालयस्य अन्ये वरिष्ठाः अधिकारिणश्चापि उपस्थिताः आसन्। ऊर्जा मंत्री आर.के. सिंह प्रोक्तवान् यत् विद्युत् वितरण क्षेत्रस्य सुदृढीकरणस्य आधुनिकीकरणस्य च कृते 3,000,300,000 रूप्यकाणां योजना अस्ति। यद्धि विद्युत् क्षेत्रे बृहत्तमी योजना वर्तते। योजनायाः अन्तर्गतं समेषामपि अपेक्षा पूर्त्यर्थम् आधुनिक भविष्यस्य कृते सुसज्ज वितरण क्षेत्रस्य निर्माणाय नव्यपीठिकायाः परिष्काराणां प्रारम्भः करिष्यते। अमुना प्रोक्तं यत् प्रतिजनम् ऊर्जा समुत्पादनस्य लक्ष्यमस्ति अधिगतम्। सम्प्रति च विश्वसनीय विद्युदापूर्ति सुनिश्चितीकरिष्यते। सीबीएसई इति केन्द्रीय माध्यमिक शिक्षा मंडलेन 12 कक्षायाः परिणामः घोषितः अस्ति। अस्मिन् वर्षे सीबीएसई इति केन्द्रीय माध्यमिक शिक्षा मंडलस्य 12 कक्षायां प्रतिशतं 0.399 मिताः छात्राः उत्तीर्णाः जाताः सन्ति। बालकानाम् उत्तीर्णता परिणामः प्रतिशतं 0.193 मितः अवर्तत। तत्रैव बालिकानाम् उत्तीर्णता परिणामः प्रतिशतं 0.699 मितः अवर्तत। ध्येयमस्ति यत् कोरोना महामार्याः कारणेन अस्मिन् वर्षे सीबीएसई इति केन्द्रीय माध्यमिक शिक्षा मंडलस्य 10म्याः 12 कक्षायाश्च परीक्षाः निरस्तीकृताः आसन्। छात्राणां परिणामः मूल्याङ्कन सूत्रविधिना घोषितः अस्ति। प्रवर्तन निदेशालयेन महाराष्ट्रस्य पूर्व गृहमन्त्रिणे अनिल देशमुखाय तत्पुत्राय ऋषिकेश देशमुखाय च नूतन समन पत्रं प्रख्यापितम्। उभावपि शतकोटिरूप्यकाणां वञ्चना प्रकरणे सोमवासरे परिपृच्छार्थं समाहूतौ। 52 इफ्फी इति भारतीय अन्ताराष्ट्रिय चलच्चित्र महोत्सवेन एषमः भारतीय पैनोरमा इति कृते प्रविष्टि आमन्त्रणस्य घोषणा विहिता अस्ति। भारतीय पैनोरमा वस्तुतः इफ्फी महोत्सवस्य एकः प्रमुखः घटकः अस्ति, यदन्तर्गतं चलच्चित्रकलायाः प्रचाराय सर्वोत्तम समकालीन भारतीय चलच्चित्राणि प्रचीयन्ते। इफ्फी इत्यस्य 52 महोत्सवः अस्य वर्षस्य नवम्बर 20तः 28 पर्यन्तं नवम्बर गोवायाम् आयोक्ष्यते। केन्द्रीय सूचना प्रसारण मंत्री अनुराग ठाकुरेण ट्वीट संदेश माध्यमेन सूचितं यत् गोवायां भारतस्य 52 भारतीय अन्ताराष्ट्रिय चलच्चित्र महोत्सवे अन्तर्जालद्वारा आवेदनानां प्रपूरणस्य अन्तिमा तिथिः अगस्त 12 वर्तते। अथ च अन्य आवश्यक विवरण सहित प्रपूरित आवेदनस्य प्राप्तेः समधिगमनस्य अन्तिमा तिथिः अगस्त 23 वर्तते। चीनदेशे भारतस्य राजदूतः विक्रम मिस्री शुक्रवासरे प्रोक्तवान् यत् महामार्याः पश्चात् विश्वस्य कृते पादक्षेपः अयमस्ति यत् अस्माभिः परिस्थितेः दशां वीक्ष्य विवेकपूर्वकं व्यवहरणीयं भविष्यति इति। मैंने सभी को कोरोना महामारी के बाद की दुनिया पर बात करते सुना है। मैं कोरोना महामारी को लेकर निराशावादी नहीं हूं, लेकिन मुझे लगता है कि महामारी के बाद की दुनिया के लिए सबसे पहला कदम ये है कि हमें अब की स्थिति और हालातों से सीखना होगा। हो सकता है कि कोरोना महामारी हाल की स्मृतियों में सबसे गंभीर महामारी हो, लेकिन इसे अंतिम महामारी के रूप में नहीं देखा जाना चाहिए। भविष्य की दुनिया के लिए बेहतर और दीर्घकालिक मार्ग की आवश्यकता है, जिसमें बड़े पैमाने पर लॉकडाउन पर निर्भरता ना हो, साथ ही यात्रा पर प्रतिबंध भी ना हो, जिससे छात्र काफी हद तक प्रभावित हुए हैं।
विश्वविजेत्री स्पर्धायां वारद्वयस्य पदकविजेत्री 24-वर्षीया लवलीना बोर्गोहेनः टोक्यो ओलिम्पिक क्रीडानुष्ठाने 69 किलोग्राम भारवर्गीय स्पर्धायाः उपान्त्यचक्रे प्राविशत्। अनेन साकमेव लवलीनया भारताय एकम् अपरमपि पदकमस्ति सुनिश्चितम्। लवलीना बोर्गोहेनः प्रागुपान्त्यचक्रीयद्वन्द्वे चीन ताइपे देशीया नियेन चिन चेन इत्याख्या क्रीडिका एकं विरुध्य 4 अंकैः पराजिता आसीत्। केंद्रीय खेल मंत्री अनुराग ठाकुरः, केंद्रीय विधिनियम न्याय मंत्री किरण रिजिजूः च एतदर्थं लवलीनायै वर्धापनवचोभिः अभिनन्दितवन्तौ। के शानदार प्रदर्शन के कारण जो भारत का एक और मेडल पक्का हुआ है, मैं तो यही कहूंगा 130 करोड़ भारतीय शुभकामनाएं भेजते हैं कि आप गोल्ड मेडल जीत कर आए और देश को आपसे बहुत सारी उम्मीदें हैं और बाकी भी जितने इवेंट्स हमारे बचते हैं उसमें हमारे खिलाड़ी शानदार प्रदर्शन करें, ऐसी हमारी उम्मीद है। Super excited that our second medal in the Tokyo Olympics is confirmed, and I must congratulate Lovelina for lovely boxing. Lovelina is a very, very hard-working, dedicated and devoted boxer. Very young, prominent boxer. She's from Assam and she has made India proud. I'm extremely happy that the way she has delivered her quarter-final match. I'm very confident for semi-final and looking forward for gold. But she has confirmed a medal for India. That is something which every Indian is proud of, and we are in a complete celebration mode. टोक्यो ओलिम्पिक क्रीडानुष्ठाने अद्य भारतस्य क्रीडातारका PV सिन्धुः महिला एकल स्पर्धायाः उपान्त्यचक्रे विश्वस्य श्रेष्ठ क्रीडिकया ताई जू यिंग इत्यनया साकं स्पर्धिष्यति। वार्तासंस्करणमेतत् सम्पद्यते। अधुना अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।